गुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। महागणाधिपतये नमः। प्रणवी सरस्वती वाजेभिर्वाजनीवती महासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। ॐ आसत्येन वर्तमानो निवेशयन्नमृतं मर्त्यं च। ॐ आप्यायस्पदमेतते विस्पदस्वमवृष्णय। ॐ अग्निरमूर्धादिवक्कगत्पदे पृथिव्याय। ॐ उद्भद्यस्वाग्ने हृदयारोग्येन विष्टामूर्तेदकं सृजेधामयं च। ॐ बृहस्पते अधियधर्यो अरुहः आद्यमद्भिपादिकृतमज्जनेय। ॐ शुक्रन्दे अन्यद्यदन्ते अन्यद्विषुरूपे अहने द्यौरिवासी। ॐ शमग्निरग्निविष्करस्यन्नस्तपद सूर्यः। ॐ कयानश्चित्र आववधूति सथा वृधः सखा। ॐ केतं गृण्वन्न केतवेपेश पर्या अपेशसे। ॐ त्र्यम्बकमिजामहे सुगन्धिं पुष्टिवर्धनो। एतद् सूर्यनारायणस्वामि देवता फलप्रसाद सिद्धिद्वारा यजमानस्य उन्नत उद्योगप्राप्तिरस्तु। आदित्यादि नवग्रह अनुकूल सिद्धिद्वारा यजमानस्य शीघ्रातिशीघ्रमेव अनुकूल वधुप्राप्तिद्वारा विवाह योग्यता सिद्धिरस्तु। गृहेण धनकनक वस्तुवाहन धेनुकाञ्चन पुत्रपौत्राभिवृद्धिरस्तु। पवित्र श्री सूर्यनारायण स्वामी देवता अनुग्रह सिद्धिरस्तु।